चतुर्भुजा जगन्नाथ कंठ शोभित कौस्तुभ पद्मनाभः वेदगर्वः चन्द्रसूर्यः विलोचनः जगन्नाथ लोकनाथ नीलाद्रिः सह परोहरि दीनबन्धुर्दया सिन्धु कृपालुः च नरक्षकः कंबुपानी चक्रपाणी पद्मनाभो नरतमः जगत्तांग पालक व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजो चक्रभूपश्च भूपतिः नीलाद्रि बद्रीनाथश्च अनन्तः पुरुषोत्तमः ताक्षोध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्र वासुदेवः माधव मधुसूदनः दैत्यारिः कुण्डरीकाक्षो वनमालिः बलप्रियः ब्रह्म विष्णु तुष्मी वंशो मुरारिः कृष्णकेशवः श्रीराम सच्चिदानन्द गोविन्दः परमेश्वरः विष्णुर्विष्णुर्महाविष्णुर्प्रभः विष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महजतः महर्षिः कपिलाचार्यो लोकाचार्यः सुरहरिः